ಓಂ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿಃ ಓಂ. ಶುಕ್ಲಾಂಬರಧರೌ ವಿಷ್ಣುಂ ಶಶಿವರ್ಣಂ ಚತುರ್ಭುಜಂ ಪ್ರಸನ್ನವದನಂ ಧ್ಯಾಯೇತ್ ಸರ್ವವಿಘ್ನೋಪಶಾಂತಯೇ. ಗುರುರ್ಬ್ರಹ್ಮ ಗುರುರ್ವಿಷ್ಣುಃ ಗುರುರ್ದೇವೋ ಮಹೇಶ್ವರಃ. ಗುರುಃ ಸಾಕ್ಷಾತ್ ಪರಬ್ರಹ್ಮ ತಸ್ಮೈ ಶ್ರೀ ಗುರವೇ ನಮಃ. सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा. ध्यानं पीताम्बरं करविराजित शङ्खचक्र कौमोदकी सरसिजं करुणासमुद्रं राधा सखायमधिसुन्दर मन्दहासं वातालयेश मनिषं हृदि भावयामि. अथ श्रीमन्नारायण ओम नमो भगवते वासुदेवाय. ओम श्री कृष्णाय परब्रह्मणे नमः. अथ श्रीमन्नारायणीयं षोडशं दशकं नरनारायणावतार वर्णनं दक्षयाग वर्णनं च. दक्षो विरिञ्च तनयोत मनोस्तनूजां लब्ध्वा प्रसूतिमिह षोडश चापकन्याः. धर्मे त्रयोदश ददौ पितृषु स्वताञ्च स्वाहां हविर्भुजि सतीं गिरिशे त्वदंसे. मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तं नारायणं नरसकं महितानुभावं. यज्जन्मनि प्रमुदिता कृततूर्यघोषाः पुष्पोत्करान् प्रववृषोर्नुनुवुः सुरौघा. दैत्यं सहस्रकवचं कवचैः परीतं साहस्रवत्सर तपःसमराभिलव्यैः. पर्याय निर्मित तपःसमरौ भवन्तौ शिष्टैककङ्कटममुन्यगतां सलीलम्. अन्वाचरन्नुपदिशन्नपि मोक्षधर्मं त्वं भ्रातृमान् पदरिकाश्रममध्यवात्सीः. शक्रोत ते समतपोबलनिस्सहात्मा दिव्यांगना परिवृतं प्रजिगायमारं. कामो वसन्तमलयानिलबन्धुशाली कान्ता कडाक्ष विशिखैर्विगसत् विलासैः. विद्यन्मुहुर्मुहुरकम्पमुदीक्ष्य च त्वां भीतस्त्वयात जगदे मृदुहास भाजा. भीद्यालमङ्गज वसन्त सुराङ्गनावः मन्मानसन्त्विगजुषध्वमिति ब्रुवाणः. त्वं विस्मयेन परितस्त्वता मतैषां प्रादर्शयस्व परिचारककातराक्षीः. सम्मोहनाय मिलिता मदनादयस्ते त्वद्दासिका परिमलै किल मोहमापुः. दत्तां त्वया च जगृहुस्त्रपयैव सर्वस्वर्वासि गर्वसमनीं पुनरुर्वशीं तां. दृष्ट्वोर्वशीं तव कदाञ्च निशम्य शक्रः पर्याकुलो जनिभवन् महिमावमर्षात्. एवं प्रशान्तरमणीयतरावधातारात् त्वत्तोधिको वरद कृष्ण तनुस्त्वमेव. दक्षस्तु धातुरतिलालनयारजोन्धः नात्यादृतस्त्वयि च कष्टमशान्तिरासीत्. येन व्यवृन्ध स भवत्तनुमेव शर्वं. यज्ञे च वैरपिशुने स्वसुताव्यमानेत्. क्रुद्धे समर्थित मगसतु कृतशीर्षः
देवप्रसादितहरा दत्तलब्धजीवः त्वत्पूरितक्रतुवर पुनरापशान्तिं सत्वं प्रशान्तिकर पाहि मरुत्पुरेश इति श्रीमन्नारायणीये नारायणावतारवर्णनं दक्षयागवर्णनं चेति षोडशं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते, नारायणाखिल गुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीयं सप्तदशं दशकं ध्रुवचरितवर्णनम्। उत्तानपादनृपतेर्मनुनन्दनस्य जाया बभूव सुरुचिर्नितरामभीष्टा अन्या सुनीतिरिति बद्धुरनातृता सा त्वामेव नित्यमगधिः शरणं कथाभूत् अङ्गे पितुः सुरुचिपुत्रकमुत्तमन्तं दृष्ट्वा ध्रुवः किल सुनीति सुतोधिरोक्ष्यन् आचिक्षिपे किल शिशुः सुतरां सुरुच्या दुस्सन्त्यजा खलु भवद्विमुखैरसूया त्वन्मोहिते पितरि पश्यति दारवश्ये दूरं दुरुक्तिनिहतः स गतो निजाम्बाम् सापि स्वर्गमगति सन्तरणाय पुंसां त्वत्पादमेव शरणं शिशवे शशंस आकर्ण्य सोऽपि भवतच्चन निश्चितात्मा माने निरेत्य नगरात् किल पञ्चवर्षग सन्दृष्ट नारद निवेदित मन्त्रमार्गः त्वामाराध तपसा मधुगाननान्ते ताते विषण्ण हृदयेन करिं कथेन श्रीनारदेन परिसान्त्वित चित्तवृत्तौ बालस्त्वदर्पितमनाक्रमवर्धितेन निन्ये कठोर तपसा किल पञ्चमासान् तावत् तपोबल निरुच्छ्वसिते दिगन्ते देवातितस्त्वमुदयत् करुणाद्रचेताः त्वद्रूपचित्रसनिलीनमते पुरस्ताद् आविर्बभूविद्ध विभो गरुडाधिरूढः त्वद्दर्शन प्रमद भारतरङ्गितन्तं दीर्घ्यान् निमग्नमिव रूपरसायनेते तुष्टुषमाणमवगम्य कपोलदेशे सम्पृष्टवानसिदरेण तथादरेण तावत् विबोध विमलं प्रणुवन् वन्दमेनम् आभाषतास्त्वमवगम्य तदीयभावं राज्यं चिरं समनुभूय भजस्व भूयः सर्वोत्तरं ध्रुवपदौ विनिवृत्तिहीनम् इत्युचिषि त्वयि गते नृपनन्दनोच्चौ आनन्दिता किल जनो नगरीमुपेतः रेमे चिरं भवदनुग्रहपूर्णकामः ताते गते च वनमातृतराज्यभारः यक्षेण देव निहते पुनरुत्तमेऽस्मिन् यक्षैः स युद्धनिरतो विरतो मनोक्त्या शान्त्या प्रसन्न हृदया धनदादुपेतात् त्वद्भक्तिमेव सुदृढामवृणोन्महात्मा अन्ते भवत्पुरुषनीत विमानयातः मात्रा समन्ध्रुवपदे मुदितोऽयमास्ते एवं स्वपृत्य जनबाललोलधिस्त्वं वातालयादिबनिरुन्दिममायौघान्
इति श्रीमन्नारायणीये ध्रुवचरितवर्णनं नाम सप्तदशं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते, नारायणाखिलगुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीयम् अष्टादशं दशकं पृथुचरितवर्णनं। जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनिसुतः सवेन नामा। तद्दोषव्यधितमदिः स राजवर्यः त्वत्पादे निहितमना वनं कक्तोऽभूत्। पापोऽपि क्षितितलपालनाय वेनः बौरातेरुपनिहितः कठोरवीर्यः। सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्ययन्यरौत्सीत्। सम्प्राप्ते हितकथनाय तापसौघे मत्तोऽन्यो भुवनपतिर्न कश्चनेति। त्वन्निन्दावचनपरो मुनीश्वरैस्तैः शापाग्नौ शलभदशामनायिवेनग। तन्नाशात् खलजनभिरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे। त्यग्दाहे परिमतिता तथोरुदण्डात्तोर्दण्डे परिमतिते त्वमाविरासीः। विख्यातः पृथुरिति तापसोपदिष्टैः सूक्ताद्यैः परिणुतभाविभूरिवीर्यः। वेनात्या कबलित सम्बदन् दरिद्रीम् आक्रान्तान् निजधनुषा समामकार्षीः। भूयस्तान् निजकुलमुख्यवत्सयुक्तैः देवात्यैः समुचितचारुभाजनेषु। अन्नादीन्यभिलषति तानि यानि तानि स्वच्छन्दं सुरभितनु मधुदुहत्वम्। आत्मानं यजति मकैस्त्वयि धृतामन् आरब्धे शततमवाजिमेधयागे। स्पर्धालुशतमकयेत्य नीचवेषग कृत्वा स्वन्तव तनयात् पराजितोऽभूत्। देवेन्द्रं मुहुरिति वाजिनं हरन्तं वह्नौ तं मुनिवरमण्डले जुहुषौ। रुन्धाने कमलभवे क्रतो समाप्तौ साक्षात् त्वं मधुरि पुमैक्षता स्वयं स्वं। दत्तौ वरमुपलभ्य भक्तिमेकां गङ्गान्ते विहितपद कदापि देव। शस्त्रस्तं मुनिनिवहं हितानि संशन् ऐच्छिष्टासनकमुखान् मुनीन् पुरस्तात्। विज्ञानं सनकमुखोदितं दधानः स्वात्मानं स्वयमगमो वनान्तसेवी। तत्तादृक्पृथुवपुरीश सत्वरं मे रोगौघं प्रशमय वातगेहवासिन्। इति श्रीमन्नारायणीये पृथुचरितवर्णनं नाम अष्टादशं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते, नारायणाखिलगुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीयम् एकोनविंशं दशकं प्राचेतस कथानुवर्णनम्। पृत्तोस्तु नप्ता पृथुधर्मकर्मटः प्राचीन बर्हिर्युवतौ शतधृतौ। प्राचेतसो नाम सुचेतससुतान् अजीजनत्वत् करुणाङ्कुरानिव।
पितुः शुश्रूषा निरतस्य शासनात् भवत्तपस्याभिरता दशाभिते पयोनिधिं पश्चिममेत्य तत्तटे सरोवरं सन्ददृशुर्मनोहरम् तदा भवतीर्थमिदं समागतः भवो भवत्सेवकदर्शनातृतः प्रकाशमासाद्य पुरप्रचेतसाम् उपादिशद्भक्ततमस्तवस्तवम् स्तवञ्च बन्तस्तममि जलान्तरे भवन्तमासे विशतायुतं समाह भवत्सुखास्वादरसादमेष्वियान् बभूव कालो ध्रुववन्न शीघ्रता तपोभिरेषां मतिमात्रवर्धिभिः स यज्ञहिंसा निरतोऽपि पावितः पितापि तेषां गृहयातनारद प्रदर्शितात्मा भवतात्मदाययौ कृपाबलेनैव पुरप्रचेतसां प्रकाशमागाः पतगेन्द्रवाहनः विराजिचक्रादिवरायुधां शुभिः भुजाभिरष्टाभिरुदञ्जिदत्युतिः प्रचेतसान्तावदया सतामपि त्वमेव कारुण्यभरात्वरानदाः भवद्विचिन्तापि शिवाय देहिनां भवद्वसौ रुद्रनुदिश्च कामदा अवाप्य कान्तान् तनयां महीरुहां तया रमध्वन् दशलक्षवत्सरीं सुदोस्तु दक्षो ननु दक्षिणा च मां प्रयास्यथेदि न्यगदो मुदैव तान् ततश्च ते भूतलरोधिनस्तरून् क्रुधात् दहन्तो द्रुहिणेन वारिताः द्रुमैश्च तत्तान् तनयामवाप्यतां त्वदुक्तकालं सुखिनोभिरेमिरे अवाप्य दक्षं च सुदं कृताद्वराः प्रचेतसो नारदलब्धया धिया अवापुरानन्दपदं तथा विदः त्वमेष वातालयनाथ पाहि माम् इति श्रीमन्नारायणीये प्राचेतस कथानुवर्णनं नाम 19 दशकं समाप्तम्। नारायणाखिल गुरो भगवन्नमस्ते, नारायणाखिल गुरो भगवन्नमस्ते। अत श्रीमन्नारायणीयं 20तमं दशकं ऋषभयोगीश्वर चरितवर्णनं प्रियव्रतस्य प्रियपुत्र भूतात् आग्नेत्र राजा दुदितो हि नाभिः त्वां दृष्टवानिष्टदमिष्टिमध्ये तवैव तुष्ट्ये कृतयज्ञकर्मा अभीष्टुतस्तत्र मुनीश्वरैस्त्वं राज्ञः स्वतुल्यं सुतमध्यमानः स्वयं जनिष्येऽहमिति ब्रुवाणः तिरोदधा बर्हिषि विश्वमूर्ते नाभिप्रियायामतमेरुदेव्यां त्वमंशतो भूरिषभाभिधानः अलोकसामान्य गुणप्रभाव प्रभाविताशेष जनप्रमोदः त्वयि त्रिलोकी भृतिराज्यभारं निधाय नाभिः सह मेरुदेव्या तपोवनं प्राप्य भवन्निषेवे गतः किलानन्दपदं पदन्ते इन्द्रस्त्वदुत्कर्ष कृतादमर्षात्
बवर्षनास्मिन् न जनाभवर्षे यदा तदा त्वन्निजयोगशक्त्या स्ववर्षमेन व्यददासु वर्षम् जितेन्द्र दत्तां कमनीं जयन्तीम् अत्तोद्वर्घन्नात्मरताशयोऽपि अजीजनस्तत्र शतं तनूजान् येषां क्षितिशो परदोक्रजन्मा न वा भवन् योगिवरा न वान्ये त्वपालयन् भारतवर्षखण्डान् सैकात्वसीतिस्तव शेषपुत्राः तपोबलात् भूसुरभूयमीयुः उक्त्वा सुदेभ्योऽथ मुनीन्द्र मध्ये विरक्तिभक्तयन्वितमुक्तिमार्गम् स्वयं गतः पारमहंस्य वृत्तिम् अधा जडोन्मत्तपिशाचचर्यां परात्मभूतोऽपि परोपदेशं कुर्वन् भवान् सर्वनिरस्यमानः विकारहीनो विचचार कृत्स्नां महीमहीनात्मरसाभिलीनः शयूव्रतं गोमृगकाकचर्यं चिरं चरन्नाप्यपरं स्वरूपं दवाहृताङ्गकुडकाचले त्वं तापान् ममापाकुर्वातनाथ। इति श्रीमन्नारायणीये ऋषभयोगीश्वरचरितवर्णनं नाम 50तमं दशकं समाप्तम्। नारायणाखिल गुरो भगवन् नमस्ते। नारायणाखिल गुरो भगवन् नमस्ते। अथ श्रीमन्नारायणीयम् 51तमं दशकं जम्बूद्वीपादिषु भगवदुपासना प्रकारवर्णनम्। मध्योद्भवे भुव इलावृतनाम्नि वर्षे गौरी प्रधान वनिता जनमात्रभाजी सर्वेण मन्त्रनुदिभिः समुपास्यमानम् संकर्षणात्मकमदीश्वर संश्रये त्वाम् भद्राश्वनामक इलावृतपूर्ववर्षे भद्रश्रवो ऋषिभिः परिणूयमानम् कल्पान्तगूढनिगमोद्धरणप्रवीणम् ध्यायामि देवहयशीर्षतनुं भवन्तम् ध्यायामि दक्षिणगते हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिसेव्यमाणम् उत्तुङ्गशान्तधवलाकृतिमेघशुद्धज्ञानप्रदन्नरहरिं भगवन् भवन्तम् वर्षे प्रतीचि ललितात्मनि केतुमाले लीला विशेष ललित स्मित शोभनांगम् लक्ष्म्या प्रजापति सुतैश्च निश्चेव्यमाणम् तस्याः प्रियाय धृतकामतनुं भजे त्वाम् रम्येह युतिचित् खलु रम्यहर्नाम्नि वर्षे तद्वर्षनाथमनुवर्य सपर्यमाणम् भक्तैकवत्सलममत्सुरहृत्सुभान्तम् मत्स्याकृतिं भुवननाथ भजे भवन्तम् वर्षं हिरण्मय समाह्वयमौत्तराहम् आसीनमद्रिधृतिकर्मटकामठाङ्गम् संसेवते पितृगणप्रवरोर्यमायम् तन्त्वां भजामि भगवन् परचिन्मयात्मन् किञ्चोत्तरेषु कुरुषु प्रियया धरण्या संसेवितो महितमन्त्रनुदिप्रभेदैः दंष्ट्राग्रगृष्ट कनभृष्ट गरिष्ठ वर्ष्मा
त्वं पाहि विज्ञनुत यज्ञवराहमूर्ते। यां यां दिशं भजति किं पुरुषाख्यवर्षे संसेवितो हनुमता दृढभक्तिभाजा। सीताभिराम परमाद्भुतरूपशाले रामात्मगः परिलसन् परिपाहि विष्णु। श्रीनारदेन सग भारतखण्डमुख्यैः त्वं साङ्ख्ययोगिनुदिभिः समुपास्यमानः। आकल्पकालमिह साधु जनाभिरक्षि नारायणो नरसखः परिपाहि भूमन्। प्लाक्षेकरूपमयि शाल्मल इन्दुरूपं द्वीपे भजन्ति कुशनामनिवह्निरूपं। क्रौञ्चेम्पुरूपमत वायुमयं च शाके त्वां ब्रह्मरूपमपि पुष्करनाम्नि लोकाः। सर्वै ध्रुवादिभृडुप्रकरैर्ग्रहैश्च पुच्छादिकेष्ववयवेष्वभिकल्प्यमानैः त्वं सिंशुमारवपुषा महतामुपास्यः। सन्ध्यासु रुन्धि नरकं मम सिन्धु शायिन् पातालमूलभुवि शेषतनुं भवन्तं लोलैककुण्डलविराजिसहस्रशीर्षं नीलाम्बरं धृतहलं भुजगाङ्गनाभिः जुष्टं भजे हरगदान् गुरुगेहनाथ। इति श्रीमन्नारायणीये जम्बूद्वीपादिषु भगवदुपासना प्रकारवर्णनं नाम एकविंशतितमं दशकं समाप्तं। नारायणाखिल गुरो भगवन् नमस्ते। नारायणाखिल गुरो भगवन् नमस्ते। अथ श्रीमन्नारायणीयं द्वाविंशतितमं दशकम् अजामिलोपाख्यानम्। अजामिलो नाम महीसुरः पुरा चरन् विभो धर्मपथान् गृहाश्रमे। गुरोर्गिराकाननमेत्य दृष्टवान् सुदृष्टशीलां कुलटां मदाकुलां। स्वतः प्रशान्तोऽपि तदा हृदाशयः स्वधर्ममुत्सृज्य तया समारमन्। अधर्मकारी दशमी भवन् पुनः दधौ भवन् नामयुते सुते रतिं। समृत्युकाले यमराज किङ्करान् भयङ्करां स्त्रीनभिलक्षयन् भिया। पुरा मनात्वस्मृतिवासना बलात् जुहाव नारायण नामकं सुतं। दुराशयस्यापि तदा त्वनिर्गतत्वदीयनामाक्षरमात्रवैभवात् पुरोभिपेतुर्भवतीय पार्षदाः चतुर्भुजाः पीतपटा मनोरमाः। मुञ्च सम्भाष्य विकर्षतो भटान् विमुञ्चतेत्यारुरुधुर्बलादमि। निवारितास्ते च भवज्जनैस्तदा तदीयपापन्निखिलन्यवेदयन्। भवन्तु पापानि कथन्तु निष्कृते कृतेऽपि भो दण्डनमस्ति पण्डिताः। न निष्कृति विदिता भवातृषां यदि प्रभो त्वत्पुरुषा पभाषिरे। श्रुतिस्मृतिभ्यां विहिता व्रतादयः पुनन्ति पापन्नलुनन्ति वासनाम्। अनन्तसेवा तु निकृन्तदित्वयि अनन्तसेवा तु निकृन्तदित्वयि इति प्रभो त्वत्पुरुषा पभाषिरे। अनेन भो जन्म सहस्रकोटिभिः
कृतेषु पापेष्वपि निष्कृतिकृता यदग्रही नाम भयाकुलो हरेः इति प्रभो त्वत्पुरुषा बभाषिरे निर्नाम बुद्ध्यापि मुकुन्द कीर्तनं दहत्य घौघान् महिमास्य तादृशः यथाग्निरेधांसि यथौषधं गदान् यदि प्रभो त्वत्पुरुषा बभाषिरे इत्तीरितैर्याम्य भटैरपाश्रुते भवत्भटानां च गणे तिरोहिते भवत्स्मृतिं कञ्चन कालमाचरन् भवत्पदं प्रापि भवत्भटैरसौ स्वकिङ्करवेदन शङ्कितो यमः त्वदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयभृत्यान् शिक्षतुच्चकैः सदेव वातालयनाथ पाहि माम् इति श्रीमन्नारायणीये अजामिलोपाख्यानं नाम 22तमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीयं 23तमं दशकं दक्षचरितं चित्रकेतूपाख्यानं च प्राचेतसस्तु भगवन्नपरो हि दक्षः त्वत्सेवनव्यधित सर्गविवृद्धिकामः आविर्बभूवित तदालस दष्टबाहुः तस्मै वरं ददितताञ्च वधूमसिग्नीं तस्यात्मजास्त्वयुक्तमीश पुनः सहस्रं श्रीनारदस्य वचसा तव मार्गमापुः नैकत्र वासमृषये समुमोच शापं भक्तोत्तमस्तृषिरनुग्रहमेव मेने षष्ट्या ततो दुहितृभिः सृजत कुलौघान् दौहित्रसूनुरत तस्य स विश्वरूपः त्वस्तोत्रवर्मितमजापयतीन्द्रमाजौ देवत्वदीय महिमा खलु सर्वजैत्रः प्राक्षोरसेन विषये किल चित्रकेतुः पुत्राग्रही नृपतिरङ्गिरसप्रभावात् लब्ध्वैकपुत्रमत तत्र हते सपत्नी सङ्घैरमुख्य तव शस्तव माययासौ तन्नारतस्तु सममङ्गिरसा दयालुः सम्प्राप्य तावद् पतर्ष्य सुतस्य जीवम् कस्यास्मि पुत्र इति तस्य गिरा विमोहं त्यक्त्वा द्वतर्चन विधौ नृपतिन्ययुङ्क्त स्तोत्रं च मन्त्रमपि नारदतोत्त लब्ध्वा तोषाय शेषवपुषो ननु ते तपस्यन् विद्याधराधिपतितां सखि सप्तरात्रे लब्ध्वाप्यकुण्ठमतिरन्व भजत् भवन्तम् तस्मै मृणालधवलेन सहस्रशीर्ष्णा रूपेण बद्धनुति सिद्ध गणावृतेन प्रादुर्भवन्न चिरतो नुदिभिः प्रसन्नः तद्वात्म तत्त्वमनुगृह्य तिरोदधात्त त्वद्भक्तमौलिरतसोऽपि च लक्षलक्षं वर्षाणि हर्षुलमना भुवनेषु कामं सङ्कापयन् गुणगणन् तव सुन्दरीभिः सङ्गातिरेकरहितो ललितं चचार
अत्यन्तसङ्गविलयाय भवत्प्रणुन्नः नूनं सरूप्य गिरिमाप्य मगत्समाजे निःशङ्गमङ्ककृतवल्लभमङ्गचारिं तं शङ्करं परिगसन् नुमयाभिषेपे निःसम्भ्रमस्त्वयमयाचितशापमोक्षग वृत्रासुरत्वमुपगम्य सुरेन्द्रयोधि भक्त्यात्मतत्त्वगतनैः समरे विचित्रं शत्रोरभिप्रमपास्य गतः पदन्ते त्वत्सेवनेन दितिरिन्द्रवधोत्यतापि तान् प्रत्युत्थेन्द्र सुहृदो मरुतोऽभिलेभि दुष्टाशयेऽपि शुभदैव भवन्निषेवा तत्तादृशस्त्वमवमां पवनालयेश इति श्रीमन्नारायणीये दक्षचरितं चित्रकेतुपाख्यानं चेति त्रयोविंशतितमं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते।